योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अस्माकं सर्वेषां प्रप्रथमस्मरणीयाः एतस्य प्रभासतीर्थस्य एतस्य श्रावणमासस्य च अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, भगवन्तः रसराजप्रभवः, अस्माकं सद्गुरवः पूज्याः गुरवः तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः समुपासकाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारं श्रावणमासे कृष्णपक्षे द्वितीयायां सोमवासरे एतदनुसारम् ऑगस्ट मासस्य 11 दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्र अवसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं मङ्गलाचरणपूर्वकं वयं मङ्गलमयीं यात्रां कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः अहं पदार्थनिरूपणं कुर्वन्ति, अहं पदार्थं निरूपयन्ति। तर्हि अत्र अस्माभिः चर्चा क्रियते यस्य श्लोकस्य यावती चर्चा कर्तव्या भवति तावती कर्तुं शक्यते, किन्तु अस्माभिः विरामः देयः भवति, नान्यथा अयं तु दीर्घतरः व्यापारः। विकारिणां सर्वविकारवेत्ता नित्याविकारो भवितुं समर्हति। मनोरथस्वप्नसुषुप्तिषु स्फुटं पुनः पुनर्दृष्टमसत्त्वमेतयोः। एतस्य श्लोकस्य कः तात्पर्यार्थः, अहं पदार्थनिरूपणे एतस्य श्लोकस्य किं योगदानं, किं कथयति पद्यमिदं, तर्हि तस्मिन् विषये अस्माभिः काचित् चर्चा कृता, काचित् च क्रियते। तर्हि एकं शरीरमस्ति स्थूलं शरीरम्, एकं शरीरमस्ति सूक्ष्मशरीरम्। आभ्यां द्वाभ्यां शरीराभ्याम् अपि यः एकः ज्ञेयः विषयः वर्तते, सः विषयः अस्ति अहं पदार्थः। एतस्य स्थूलशरीरस्य एतस्य सूक्ष्मशरीरस्य च इदमेव सार्थक्यं वर्तते। यदा अनेन शरीरेण वा आभ्यां शरीराभ्याम् अस्माभिः अहं पदार्थस्य किं तात्पर्यं, कः बोधः, तदेव ज्ञेयं वर्तते। किन्तु द्वयोः शरीरयोः अवलोकनं कर्तुं शक्यते।
अनुभवं कर्तुं शक्यते। यद् इदं स्थूलं शरीरमस्ति, इदं सूक्ष्मं शरीरमस्ति। अतः प्रत्यक्षः अनुभवः भवति चेत् अत्र एकं महत्त्वपूर्णं वाक्यं सावधानेन श्रोतव्यं। प्रत्यक्षम् अनुभवं कर्तुं यत् शक्यते तदसत्यम्। अर्थात् स्थूललोचनाभ्यां यत्किमपि प्रत्यक्षं भवति, नेत्रयोः पुरस्तात् भवति, तत्सर्वम् असत्यम्। अहं पदार्थे सूक्ष्मातिसूक्ष्मस्य अनुभवः कर्तव्यः अस्ति इति न, अनुभूतिः कर्तव्या अस्ति इति, तत् सत्यम्। तर्हि अत्र श्लोके यत् स्थूलं शरीरं सूक्ष्मशरीरम् एतयोः शरीरयोः वा अभ्यां शरीराभ्यां यः अनुभवः भवति तदसत्यम्। शरीरस्य अनुभवः असत्यः। एवं च तन्न नित्यं। स्थूल शरीरेण सूक्ष्म शरीरेण यः अनुभवः भवति सः अनुभवः नित्यः न भवति, नित्यः अनुभवः नास्ति। अतः एतत् सर्वम् असत्यम् इति असत्यस्य परिभाषायाम् आगच्छति। तर्हि अयम् एकः विषयः बहु ध्यानेन स्मर्तव्यः। स्थूल शरीरेण सूक्ष्म शरीरेण यः अनुभवः भवति तदसत्यं तद अनित्यं च। एवं च अस्माकं मनसि संकल्पाः समुत्पन्नाः भवन्ति, अर्थात् मनसि विचाराः समुत्पन्नाः भवन्ति। तर्हि तेषां विचाराणामपि यदि अस्माभिः विचारः क्रियते चेत् तत्र एका अवस्था भवति स्वप्नावस्था, एका अवस्था भवति सुषुप्त्यावस्था। एतयोः द्वयोः विश्लेषणं क्रियते चेदपि ज्ञातुं शक्यते यद् अत्र स्वप्नद्रष्टा कश्चिदस्ति। मया स्वप्नः दृष्टः, तर्हि एतस्य स्मृतिः पुनः कः धारयति? एकं। द्वितीयम्, अस्माभिः पूर्वमपि चर्चितमस्ति, सुखमहमस्वाप्सं सुखपूर्वकं निद्रां प्राप्तवान्। तर्हि निद्रायां तु किमपि ज्ञानं न भवति, किन्तु तथापि जागृतावस्थायाम् आगत्य मया सुखपूर्वका वा सुखपूर्वकी निद्रा लब्धा इति ज्ञानं कस्य अस्ति? तत्र अहं पदार्थः विराजते। इदम् एकम् अत्र कथनस्य तात्पर्यम्। यदा वयं स्वप्नावस्थायां भवामः तदानीं सुषुप्त्यावस्थायाः शरीरं न भवति, अनुपलब्धं भवति। यदा सुषुप्त्यावस्थायां भवामः तदानीं स्वप्नावस्थायाः शरीरम् अनुपलब्धं भवति। यदा जागृतावस्थायां भवामः तदानीं सुषुप्त्यावस्थायाः स्वप्नावस्थायाः शरीरम् अनुपलब्धं भवति। तर्हि स्वप्नावस्थायां यदि अस्माकं कलहः केनचित् भवति, यदयं मम शत्रुः अस्ति, अनेन मम एतावद् अहितं कृतमस्ति, एतत् सर्वं जागृतावस्थायां तु तथापि वयं जागृताः भवामः इति कृत्वा कदाचित् तथा न कुर्मः, किन्तु सा एव वासना, स एव विचारः, स एव कल्पान्तः अस्मासु विराजते चेत् स्वप्नावस्थायां पुनः ते सर्वेपि विचाराः समुत्थिताः भवन्ति। तर्हि स्वप्नावस्थायामपि अस्माकं कलहः भवति केनचित् सः अस्माकं शत्रुः अस्ति, महान् कलहः सञ्जातः, अनेन मम बहु अहितं कृतमस्ति। एतादृशाः स्वप्नाः अस्माभिः विलोकिताः। एवं च तस्मिन् स्वप्नावस्थायां कश्चित् ताडयति, उष्णपदार्थं स्पृशति, स्पर्शयति, तेन कारणेन कदाचित् अस्माकं जागरणं भवति। पुनः जागृतावस्थायाम् अस्माभिः अवलोक्यते चेत् शरीरे यः उष्णः स्पर्शः कृतः आसीत् तस्य चिह्नमपि न दृश्यते। अस्माभिः विचार्यते मया तु बहु तापः, बहु उष्णता
अनुभूता, किन्तु इदानीं तु नास्ति। अनुभूतिशब्दस्य अत्रापि प्रयोगः न भविष्यति। अनुभवः वर्तते यद् स्वप्नावस्थायां केनचित् सह कलहः सञ्जातः, तत्र ताडनं प्रताडनं जातं, तत्र उष्णपदार्थः स्पृष्टः, अनुभवः जातः। कारणं यदा जागृतावस्था सम्प्राप्ता तस्मिन् समये न कलहः आसीत्, न शत्रुः आसीत्, न उष्णपदार्थः आसीत्, न शरीरे चिह्नम् आसीत्, किमपि नासीत्। तर्हि अयमपि एकः अनुभवः, किन्तु जागरणानन्तरम् अस्माभिः ज्ञातुं शक्यते स्वप्ने यत्किमपि विलोकितं तत्सर्वं मिथ्या आसीत्, असत्यमासीत्, अनित्यमासीत्। अत्र पुनः तदेव उक्तं वर्तते, जागृतावस्थायाम् अस्माभिः किमपि नानुभूयते, स्वप्नावस्थायां यः शत्रुः अस्माभिः विलोकितः जागृतावस्थायां पुनः सः न भवति, तर्हि सर्वमनित्यं। पश्चात् कश्चित् तत्र आगत्य न कथयति यद् भवता यः अनुभवः कृतः सः अनुभवः स्वप्नावस्थायाः आसीत्। अस्माभिः स्वयमेव ज्ञातुं शक्यते यत् स्वप्नावस्थायां मया एतत् सर्वम् अनुभूतम्, अनुभूतम्, इदानीं तु सर्वम् अनुपलब्धं वर्तते, एतादृशं किमपि नासीत्, सा स्वप्नावस्था आसीत्। स्वयमेव ज्ञानं भवति, सा तु स्वप्नावस्था आसीत्, तत्सर्वम् असत्यमासीत्, तत्सर्वम् अनित्यमासीत्, तत्सर्वं मिथ्या आसीत्। कश्चित् उपदेष्टा न भवति तस्मिन् समये, तथापि अस्माभिः विचिन्त्य निर्णयः क्रियते यदि इयं स्वप्नावस्था, सर्वं मिथ्या, सर्वम् असत्यं, सर्वम् अनित्यम्, अनुपलब्धिः वर्तते। तर्हि स्वप्नावस्थायां यत् शरीरमासीत् तस्य शरीरस्य किं? तेन शरीरेण अनुभवः जातः, अनुभूतिः न जाता। तर्हि सः अनुभवः स्थूलशरीरेण वा सूक्ष्मशरीरेण अस्माभिः कृतः, किन्तु तथापि सः असत्यः अनुभवः, अनित्यः अनुभवः, न तु नित्य अनुभवः, अनित्य अनुभवः, मिथ्यानुभवः इति। अतः जागरणानन्तरं तत् स्वप्नावस्थायाः सत्यं सत्यं न तिष्ठति। जागृतावस्थायाम् अस्माभिः स्वयमेव अनुभूयते यत् स्वप्नावस्थायां यद् विलोकितं तत्सर्वं सत्यं नास्ति, तत्सर्वं मिथ्या अस्ति, सः अनुभवः अनित्यः अस्ति। तर्हि स्थूलं शरीरं शय्यायां सुप्तं वर्तते, सूक्ष्मशरीरे कदाचित् स्वप्नावस्थायाम् अस्माभिः अनुभवः क्रियते। अतः स्थूलसूक्ष्मशरीराभ्यां यः अनुभवः अस्माभिः सम्पादितः सः अनुभवः मिथ्या भवति, असत्यः भवति, अनित्यः भवति। त्रयः शब्दाः न विस्मर्तव्याः। स्थूलशरीरेण सूक्ष्मशरीरेण यद्यत् क्रियते तत्सर्वं मिथ्या, असत्यम्, अनित्यं च। एतदेकं स्पष्टं मनसि धर्तव्यम्। एवं च पश्चात् स्थूलशरीरमपि मिथ्या अस्ति, सूक्ष्मशरीरमपि मिथ्या अस्ति। तर्हि किं स्थूलशरीरं सत्यं, किं स्थूलशरीरं सूक्ष्मशरीरं सत्यं? न, एकमपि शरीरं सत्यं नास्ति, द्वयमपि शरीरं मिथ्या अस्ति। कारणं सुषुप्तावस्थायां न स्थूलशरीरं भवति न सूक्ष्मशरीरं भवति, स्वप्नावस्थायां स्थूलशरीरं न भवति, सूक्ष्मशरीरं भवति। किन्तु सुषुप्त्यावस्थायां स्थूलशरीरमपि न भवति, सूक्ष्मशरीरमपि न भवति। स्वप्नावस्थायां सूक्ष्मशरीरं भवति, अतः अस्माभिः तस्मिन् सूक्ष्मशरीरे कश्चित् प्रहारं करोति इति अस्माभिः अनुभूयते। किन्तु यदा जागृतावस्था भवति तस्मिन् समये इदं स्थूलशरीरे, एतस्मिन् स्थूलशरीरे मया अनुभवः कृतः इति स्वतः एव बोधः भवति। तदानीं ज्ञातुं शक्यते यत् सूक्ष्मशरीरमपि मिथ्या अस्ति। तर्हि अत्र चर्चा वर्तते, जागृतावस्थायां स्थूलशरीरं भवति, सूक्ष्मशरीरमपि भवति। स्वप्नावस्थायां स्थूलशरीरं न भवति, सूक्ष्मशरीरं भवति। एवं च सुषुप्त्यावस्थायां तुरीयावस्थायां न स्थूलशरीरं भवति न सूक्ष्मशरीरं भवति।
अतः किमपि उपलब्धं नास्ति, सर्वम् अनुपलब्धं सुषुप्त्यावस्थायाम्। अतः बहु प्रामाणिकपूर्वकं यदि अस्माभिः विचारः क्रियते चेत् अनुभवं कर्तुं शक्यते, चेत् वैज्ञानिकदृष्ट्या यदि परीक्षणं क्रियते चेत् अस्माकं सर्वेषाम् एकः समानः अनुभवः वर्तते। कः समानः अनुभवः वर्तते? उपरि अस्माभिः या चर्चा कृता, पूर्वम् अस्माभिः या चर्चा कृता, स्थूलशरीरविषये सूक्ष्मशरीरविषये एतयोः द्वयोः शरीरयोः अनुभवविषये, एवं च स्वप्नावस्थायाम् अस्माभिः सह यत्किमपि भवति तत्सर्वम् अनित्यमस्ति, मिथ्या अस्ति, असत्यमस्ति, अस्माकं सर्वेषाम् अनुभवः। अद्यावधि अस्माभिः तादृशः एकोऽपि जनः न विलोकितः स तथा वक्तुं शक्नुयात्, मया अद्यावधि स्वप्नः न विलोकितः। विलोकितः भवति, कदाचित् स्मरणे न भवति। शास्त्रेषु स्वप्नावस्थायाः वर्णनमस्ति इत्यस्य तात्पर्यं स्वप्नावस्था सर्वेभ्यः वर्तते, न तु कस्यचित् विशिष्टपुरुषस्य कृते एव। सर्वेपि स्वप्नान् पश्यन्ति, कदाचित् स्वप्नाः स्मरणे भवन्ति, कदाचित् स्वप्नाः स्मरणे न भवन्ति। स्वप्नाः स्मरणे न भवन्ति इत्यस्य तात्पर्यं तथा नास्ति यदहं रात्रौ कदापि सुषुप्त्यावस्थायां स्वप्नावस्थायां स्वप्नमेव न पश्यामि। मिथ्या अस्ति, इदं वचनं मिथ्या अस्ति। चतस्रः अवस्थाः शास्त्रेषु वर्णिताः सन्ति, उपनिषत्सु वर्णिताः सन्ति, जागृतावस्था, निद्रावस्था, सुषुप्त्यावस्था वा स्वप्नावस्था एवं च तुरीयावस्था। तर्हि एतासां सर्वासामपि अवस्थानां वर्णनं सर्वेभ्यः वर्तते। अस्माभिस्तु तथापि श्रुतं वर्तते, न केवलं मनुष्याः स्वप्नान् पश्यन्ति, अपि तु अन्येषु जीवेषु अपि स्वप्नावस्था भवति, किन्तु तेषां पार्श्वे तु वाचा नास्ति। वाचा अस्ति किन्तु वैखरीवाणी, यया वाण्या अस्माभिः बोधः सम्प्राप्यते तादृशी वैखरीवाणी नास्ति, स्पष्टवाणी नास्ति। तेपि प्रलपन्ति, तेपि वदन्ति, तेषामपि भाषा वर्तते, किन्तु तां भाषां वयं न अवगच्छामः। अस्माकं भाषा ते अवगच्छन्ति, किन्तु तेषां भाषां वयं न अवगच्छामः। अतः तेपि कदाचित् मिलित्वा स्वप्नावस्थायाः वर्णनं कुर्वन्ति, किन्तु तद् वयं न अवगच्छामः इति कृत्वा वयं तथा विचारयामः यद् अन्येषु जीवेषु, अन्येषु प्राणिषु, अन्येषु जन्तुषु, अन्येषु खगेषु पक्षिषु स्वप्नावस्था नास्ति, तुरीयावस्था नास्ति, जागृतावस्था एव अस्ति, निद्रावस्था एव वर्तते। तथा नास्ति। याः चतस्रः अवस्थाः सन्ति ताः सर्वाः अपि अवस्थाः सर्वेभ्यः जीवेभ्यः प्राणिभ्यः वर्तते। एतन्न विस्मर्तव्यम्। किन्तु अस्माभिः आदौ अस्माकमेव याः चतस्र अवस्थाः सन्ति तेषां विश्लेषणं कर्तव्यं, परीक्षणं कर्तव्यं, मनोवैज्ञानिकदृष्ट्या वैज्ञानिकदृष्ट्या च परिशीलनं कर्तव्यम्। अस्माभिः कदापि विचारः न क्रियते। निद्रायाः अपि एकं विज्ञानं वर्तते। यदि कदाचित् पुनः तादृशः विषयः वा अवसरः आगमिष्यति चेत् तस्मिन् समये, इदानीं तु निद्रायाः प्रकरणं नास्ति, अवस्थायाः प्रकरणं वर्तते, किन्तु निद्रायाः अपि एकं विज्ञानं वर्तते। मनुष्यस्य अर्धं जीवनं निद्रायां गच्छति, तथापि सः निद्राविषये पूर्णं न जानाति। तर्हि निद्रावस्था अपि, तस्याः अवस्थायाः अपि एकं विज्ञानमस्ति। स्वप्नावस्थायाः अपि एकं विज्ञानमस्ति। स्वप्नस्य कति प्रकाराः, कति प्रकारात्मकः स्वप्नः। स्वप्नशब्द पुल्लिङ्गे भवति। ये जागृतावस्थायां भवन्ति ते एव जानन्ति यत् स्वप्नशब्द पुल्लिङ्गे भवति। नान्यथा गुर्जरभाषायाम् अस्माभिः नपुंसकलिङ्गे स्वप्नशब्दस्य प्रयोगः क्रियते। तर्हि एतेषां शरीराणाम्, एतासाम् अवस्थानाम् अपि मनोवैज्ञानिकं वैज्ञानिकं परीक्षणं कर्तुं शक्यते। एवं च अन्ततो गत्वा निर्णयः आगमिष्यति यत् स्थूलशरीरेण सूक्ष्मशरीरेण यत्किमपि भवति तत्सर्वम् अनित्यमस्ति, मिथ्या अस्ति,
असत्यमस्ति। एवञ्च यत् परिवर्तनशीलं वर्तते, जाग्रत् स्वप्न सुषुप्त्यावस्थासु अस्माभिः ये अनुभवाः सम्प्राप्ताः तेषाम् अनुभवानां विश्लेषणं कर्तव्यम्। कीदृशाः अनुभवाः अस्माभिः जागृतावस्थायां सम्प्राप्ताः? यदा जागृतावस्थायाम् अस्माकं केचन अनुभवाः अस्माभिः कृताः, यथा प्रातः उत्थाय ततः आरभ्य रात्रौ शयनं यावत् अस्माभिः बहुविधाः अनुभवाः क्रियन्ते। किन्तु यदा वयं निद्रावस्थायां, सुषुप्त्यावस्थायां, स्वप्नावस्थायां भवामः, तस्मिन् समये जागृतावस्थायां ये अनुभवाः कृताः सन्ति तेषाम् अनुभवानां किमपि मूल्यं नास्ति। कदाचित् तैः अनुभवैः एव, जागृतावस्थायां कृतैः अनुभवैः एव स्वप्नावस्थायां स्वप्नाः आगच्छन्ति। किन्तु जागृतावस्थायाम् अनुभवानां बाहुल्यं वर्तते, किन्तु स्वप्नावस्थायां तेषु अनुभवेषु कस्यचित् एकस्यैव अनुभवस्य अस्तित्वं भवति। तर्हि तस्य तात्पर्यं किम्? तम् एकम् अनुभवं विहाय अन्ये सर्वेपि अनुभवाः, ये अनुभवाः अस्माभिः जागृतावस्थायां कृताः, ते सर्वेपि मिथ्याः सन्ति। ते सर्वेपि मिथ्याः सन्ति। एवञ्च यदा स्वप्नावस्थायां विविधाः अनुभवाः भवन्ति, जागृतावस्थायां ते सर्वेपि अनुभवाः मिथ्याः भवन्ति। परिशीलनं क्रियते, विश्लेषणं क्रियते, परीक्षणं क्रियते, मनोवैज्ञानिकदृष्ट्या वा विचारः क्रियते चेत् इमं विषयम् अवगन्तुं शक्यते। तर्हि सर्वं मिथ्या प्रतीयते। जागृतावस्थायां स्थूलशरीरेण अनुभवाः भवन्ति, स्वप्नावस्थायां सूक्ष्मशरीरेण अनुभवाः भवन्ति। किन्तु स्थूलशरीरस्य ये अनुभवाः सन्ति, सूक्ष्मशरीरं तन् निषेधयति, निराकरणं न ददाति, अपि तु कथयति मिथ्या अस्ति। सूक्ष्मावस्थायां सूक्ष्मशरीरेण ये अनुभवाः कृताः सन्ति, स्थूलशरीरं यदा जागृतावस्थायां प्राप्नोति तदानीं तत् स्थूलशरीरं कथयति ते सर्वेपि अनुभवाः मिथ्याः सन्ति, अनित्याः सन्ति, असत्याः सन्ति, किमपि तात्पर्यं नास्ति तेषां। तर्हि द्वयोः अपि शरीरयोः चर्चा कृता वर्तते, स्थूलशरीरमपि अस्ति, सूक्ष्मशरीरमपि अस्ति। किन्तु स्थूलशरीरस्य अनुभवानां निषेधः सूक्ष्मशरीरेण भवति, सूक्ष्मशरीरस्य अनुभवानां निषेधः स्थूलशरीरेण भवति। एकमपि सत्यं नास्ति। सर्वाः अपि अवस्थाः असत्याः, सर्वेपि अनुभवाः मिथ्याः। तर्हि कर्तव्यकर्म किम्? एतस्य विषयस्य तात्पर्यार्थः कः? तर्हि स्थूल सूक्ष्म शरीरयोः उपरि एवञ्च याः चतस्र अवस्थाः सन्ति तासु अवस्थासु अपि उपरि तासाम् अवस्थानाम् उपरि अपि कश्चिद् वर्तते, सः अहं पदार्थः। स्वप्नावस्थायां दृष्टानां स्वप्नानां कश्चित् साक्षी भवति, जागृतावस्थायां स्थूलशरीरेण कृतानाम् अनुभवानां कश्चित् साक्षी भवति, तुरीयावस्थायां सर्वं विस्मर्यते, तथापि गतरात्रौ मया तुरीयावस्था प्राप्ता आसीत् एतादृशं ज्ञानं यस्य सविधे यस्य पार्श्वे वर्तते तादृशं तत्त्वं वर्तते अहं तत्त्वं। तादृशः पदार्थः अस्ति अहं पदार्थः। एतस्य अहं पदार्थस्य निरूपणं भगवत्पादैः क्रियते। तर्हि भवतु स्थूलशरीरं वर्तते वा सूक्ष्मशरीरम् अस्ति, किन्तु एकमपि शरीरं सत्यं नास्ति। व्यवहारदृष्ट्या अस्ति इति स्वीकर्तव्यं भवति, किन्तु सत्यम् इत्यस्य कः अर्थः भवति? सत्यस्य अर्थः भवति यत् त्रिकालाबाधितं भवति, तत् सत्यं। नान्यथा व्यवहारपक्षेण यदि अस्माभिः विचार्यते चेत् इदानीं तु अहं स्थूलशरीरेणैव व्याख्यानं करोमि, भवन्तः स्थूलशरीरेणैव व्याख्यानं शृण्वन्ति, तर्हि एतत्तु अस्माकं नेत्रयोः पुरस्ताद् वर्तते, इदम् असत्यं कथं जातम्? अत्र असत्यस्य का परिभाषा? अत्र असत्यं वक्तुं कः अवसरः? अवसरः एव नास्ति। स्थूलशरीरम् अस्ति, अहं पश्यामि, अहं वदामि, भवन्तः शृण्वन्ति, एतत् सर्वं चलति, तर्हि अत्र मिथ्या अस्ति इति कुत्र आगतम्? अत्र शास्त्रेषु प्रोक्तं वर्तते स्थूलशरीरं सत्यं नास्ति।
भूतकाले अर्थात लीट् लकारे अस्माकं शरीरं नासीत्, लीट् लकारे अस्माकं शरीरं नासीत् अर्थात परोक्षे लीट्। रामायण काले महाभारत काले यदा भगवान वेदव्यासः नारदात् पठति तस्मिन् समये अस्माकं शरीरं नासीत्। व्यासात् श्री शुकदेवः पठति तस्मिन् समये अस्माकं सविधे अस्माकं पार्श्वे शरीरं नासीत्। इदं शरीरं नासीत्, स्थूलं शरीरमपि नासीत्, सूक्ष्म शरीरमपि नासीत्। भगवता श्रीकृष्णेन यदा उद्धवाय गीता पाठिता तस्मिन् समये अस्माकम् इदं स्थूलं शरीरमपि नासीत्, सूक्ष्म शरीरमपि नासीत्। कुरुक्षेत्रे भगवता श्रीकृष्णेन भगवद्गीता श्राविता तस्मिन् समयेपि अस्माकं स्थूल शरीरं नासीत्, सूक्ष्म शरीरं नासीत्। यदि इदं स्थूल शरीरं सत्यम् अस्ति चेत् तस्य सत्यस्यापि अनुभवं कर्तुम् अस्माकं पार्श्वे अवसरः अस्ति, आसीत्, नासीत्। अतः इदं स्थूल शरीरं सूक्ष्म शरीरं च मिथ्या अस्ति, असत्यम् अस्ति। अत्र सत्यस्य यत् स्वरूपं दर्शितं वर्तते, यत् त्रिकालाबाधितं सत्यं, सत्यव्रतं सत्यपरं त्रिसत्यं, सत्यस्य योनिं निहितं च सत्ये, सत्यस्य सत्यमृत सत्यनेत्रं, सत्यात्मकं त्वां शरणं प्रपन्नः। श्रीमद् भागवत महापुराणे दशमस्कंदे भगवान वेदव्यासः श्री शुकमुखात् सत्यस्वरूपं निगदति। भगवान वेदव्यासः सत्यस्वरूपं निगदति, कथयति। त्रिकालाबाधितं सत्यम्, इदं शरीरं वर्तमान काले अस्ति, पूर्ण भविष्यत् काले इदं शरीरं भविष्यति किं न भविष्यति। अतः स्थूल शरीरस्य सूक्ष्म शरीरस्य च अस्तित्वं नास्ति, अत्र सत्यत्वं नास्ति इति अस्माभिः स्वीकर्तव्यं भवति। अस्माकं पार्श्वे अस्ति, इदानीम् अनेन शरीरेण अनुभवः भवन्ति इति कृत्वा वयं विचारयामः एतत् सर्वं सत्यम् अस्ति, अहं यत्किमपि वदामि तत् सत्यं, भवन्तः यत्किमपि शृण्वन्ति तत् सत्यं, किन्तु त्रिकालबाधितं सत्यम् इदं नास्ति। स्थूल शरीरस्य अनुभवः अपि स्थूलः भवति, सूक्ष्म शरीरस्य अनुभवः कदाचित् सूक्ष्मः अस्ति, किन्तु चिरन्तनः नास्ति, त्रिकालाबाधितः अनुभवः नास्ति। अतः स्थूल शरीरस्य अनुभवाः स्थूलाः भवन्ति, सूक्ष्म शरीरस्य अनुभवाः सूक्ष्माः भवन्ति। किन्तु अहं पदार्थ निरूपणे एतयोः शरीरयोः किमपि योगदानं नास्ति। शरीरातीतं किमपि तत्त्वं वर्तते, यथा भावातीतं त्रिगुणरहितं सद्गुरुं तन्नमामि, तत्र उक्तं भावातीतं, भावस्यापि यत्र पूर्णता भवति तादृशम् एकं तत्त्वं वर्तते। भवतु भावः वर्तते इति कृत्वा गुरुतत्त्वविषये वयं भावम् उपस्थापयामः, किन्तु भावातीतं तद्वत् अवस्थातीतं शरीरातीतं यत् तत्त्वं वर्तते तत् तत्त्वं, यः पदार्थः अस्ति सः पदार्थः अहं पदार्थः, तस्य पदार्थस्य निरूपणम् अत्र कृतं वर्तते। किन्तु सत्यस्य तात्पर्यं तु तथा भवति यत् त्रिषु कालेषु समानरूपेणैव तद्विराजते। प्राचीने भूतकाले अपि इदं शरीरं नासीत्, भविष्यस्य भविष्यत्काले अपि इदं शरीरं न भविष्यति। तर्हि कदा किं भविष्यति एतस्य शरीरस्य? त्रिकालाबाधितं सत्यं कदा भविष्यति? शरीरस्य कदापि त्रिकालाबाधितं सत्यं न भवति। यच्चिरं तिष्ठति सनातनरूपेण यद्वर्तते तदेव सत्यं वर्तते। शाश्वत तत्त्वं यदस्ति तदेव सत्यमस्ति। अतः सत्यं परं धीमहि, अत्र तदुक्तं वर्तते। अतः सत्यं तु त्रिकालाबाधितं भवति। स्थूल शरीरेण सूक्ष्म शरीरेण सत्यस्य अनुभवं कर्तुं न शक्यते। अतः एतस्य तात्पर्यम् इदमेव वर्तते यत् यस्य कदापि परिवर्तनं न भवति। अस्माकं शरीरस्य तु समये समये परिवर्तनं भवति। अस्माकं शरीरे स्थितस्य मनसः या स्थितिः वर्तते तस्याः स्थितेः समये समये परिवर्तनं भवति। बुद्धिः अपि परिवर्तनशीला भवति। अतः परिवर्तन विषये अस्माभिः तथा चर्चा कृता आसीत् यद् एकं स्थायी परिवर्तनं वर्तते, एकम् अस्थायी परिवर्तनं वर्तते। स्थायी परिवर्तनम् अर्थात् नियमानुसारं परिवर्तनं। सूर्यः प्रातः काले पूर्वस्यां दिशि भवति, सायंकाले अस्माभिः परिवर्तनम् अवलोक्यते यत् सूर्यः पश्चिमदिशि अस्ति, पूर्वस्यां दिशि नास्ति, परिवर्तनम् आगतं, किन्तु तत् स्थायी परिवर्तनम् अस्ति।
कारणं प्रतिदिनस्य अयम् उपक्रमः। पुनः द्वितीय दिवसे प्रातःकाले स सूर्यः पूर्वस्यां दिशि एव भविष्यति। स्थायी परिवर्तनमस्ति। एवं च कदाचित् अस्माभिः तथापि उच्यते यदिदं परिवर्तनं नास्ति, पूर्वस्यां दिशि एव सूर्यः भवति, अत्र परिवर्तनस्य अवकाशः नास्ति। किन्तु तत् स्थायी परिवर्तनं नैरन्तर्येण, तथापि आत्मविश्वासपूर्वकम् इदमित्थमेव अस्ति, इदमित्थमेव आसीत्, इदमित्थमेव भविष्यति इति वक्तुं शक्यते। तादृशं परिवर्तनं स्थायी परिवर्तनं। पुराकाले सत्युगपरम्परायामपि सूर्यः पूर्वस्यां दिशि एव आसीत्। एवं च यदा अग्रिमे पुनः सत्युगः आगमिष्यति तस्मिन् समयेपि सूर्यः पूर्वस्यां दिशि एव उदयाचलं प्राप्स्यति इति स्थायी परिवर्तनम्। इदमित्थम् अस्ति इति वक्तुं शक्यते। मनुष्यस्य विषये तथा वक्तुं न शक्यते, अन्येषां जीवानां प्राणिविषये तथा वक्तुं न शक्यते। अनुमानं कर्तुं शक्यते। कश्चित् पक्षी उड्डयति, तर्हि तत्र परिवर्तनमस्ति। सः खगः कुत्र गत्वा उपवेक्ष्यति, तर्हि अनुमानं कर्तुं शक्यते। किन्तु प्रातः उत्थाय खगः उड्डयनं करोति, उड्डयति, किन्तु रात्रौ पुनः नीडे आगच्छति, तत् सत्यमस्ति। तत् परिवर्तनम् आदीनं तेन परिभ्रमणं कृतं, परिवर्तनं जातं, सत्यं। रात्रौ पुनः नीडे आगतः खगः, तदपि सत्यं, किन्तु तत् स्थायी परिवर्तनमस्ति। मनुष्यः आदीनं बहिः कदाचित् परिभ्रमति, रात्रौ पुनः स्वगृहं प्राप्नोति, तर्हि गच्छति चेत् स्वगृहमेव आगमिष्यति इति एकं स्थायी परिवर्तनं वर्तते। अतः परिवर्तनविषयेपि परिवर्तनं कर्तुं न शक्यते। तादृशः अयम् एकः विचारः वर्तते। यदेकं स्थायी परिवर्तनं, द्वितीयम् अस्थायी परिवर्तनं। शरीरे स्थायी परिवर्तनानि भवन्ति। यथा षड्भावविकाराः सन्ति, अस्ति, जायते, वर्धते, विपरिणमते, अपक्षीयते, विनश्यति। तर्हि शरीरस्य एते षड्भावविकाराः समये समये समानरूपेण एव सर्वेषु शरीरेषु विद्यमानाः भवन्ति। तर्हि तत् परिवर्तनम् अस्ति। बाल्यावस्थायाम् अहं, शिशु अवस्थायाम् अहं लघुशरीरम् अधारयम्, इदानीं शरीरे विपुलता आगता, स्थूलता आगता, उन्नतं शरीरं जातं। पुनः वृद्धावस्थायां शीर्यते इति शरीरं। बाल्यावस्थायां मस्तिष्के केशाः नासन्, इदानीं सन्ति, वृद्धावस्थायां न भविष्यन्ति। तर्हि बाल्यावस्थायां केशाः न आसन्, युवावस्थायां केशाः आगताः, परिवर्तनम् आगतं। पुनः वृद्धावस्थायां न भविष्यन्ति, परिवर्तनम् आगतं, किन्तु इदं स्थायी परिवर्तनमस्ति। शरीरस्य परिवर्तनं स्थायी परिवर्तनं। समानरूपेणैव सर्वेषु शरीरेषु समानरूपेणैव सर्वं चलति, किन्तु सूक्ष्मशरीरे मनसि स्थिरता नास्ति। यत् परिवर्तनमस्ति तत् परिवर्तनं परिवर्तनशीलं परिवर्तनमस्ति। कदा कस्य मनः किं विचारयति, मानसिकपरिवर्तनं यथा अस्माभिः विचार्यते, तदर्थम् एकः शब्दः वर्तते, मानसपरिवर्तनं। तर्हि मनसि तु आदीनं बहवः विचाराः आगच्छन्ति गच्छन्ति। तेषां विचाराणां स्थायित्वमपि नास्ति, समानत्वमपि नास्ति। एतस्य विचारस्य अनन्तरम् अयमेव विचारः आगमिष्यति, इदमपि इदमित्थं वक्तुं न शक्यते। यथा रात्रौ तथा वक्तुं शक्यते यद् श्वः पुनः सूर्यः पूर्वस्यां दिशि भविष्यति इति निश्चयेन वक्तुं शक्यते। परिवर्तनमस्ति, स्थायी परिवर्तनमस्ति, किन्तु अस्माकं विचाराणां विषये तथा वक्तुं न शक्यते यद् एतस्य विचारस्य अनन्तरम् अयमेव विचारः आगमिष्यति। परिवर्तनमस्ति। यावन्तः जीवाः सन्ति सर्वेषां जीवानां मनसि विचाराः चलन्ति। सर्वेपि विचाराः भिन्नाः भिन्नाः भवन्ति, परिवर्तनशीलाः भवन्ति, अस्थायी परिवर्तनशीलाः भवन्ति। तद्वत् बुद्धिः। अतः शरीरस्य एकं परिवर्तनं, मनसः एकं परिवर्तनं, बुद्धेः वा एकं परिवर्तनं। परिवर्तनं कुत्र तिष्ठति तस्मिन् विषये निष्कर्षरूपेण इदं वच्मि। इदम् अस्माभिः ध्यानेन श्रोतव्यम्, अवगन्तव्यं च, मननं च कर्तव्यम्। आत्मावारे द्रष्टव्य, श्रोतव्य, मन्तव्यो, निदिध्यासितव्यः। किन्तु परिवर्तनविषये किं किं परिवर्तनशीलम् अस्ति, परिवर्तनात्मकं जगदस्ति, जगति अपि आदौ जगतः निर्माणं भवति, भगवान् नारायण पालनं करोति, शिवः संहारं करोति।
इदं चक्रं चलति, अत्र परिवर्तनं नास्ति। यद् मध्ये पुनः क्रमः व्युत्क्रमः कृतः केनचित् तथा न भवति। यः क्रमः कृतः अस्ति तेनैव क्रमेण चलति। परिवर्तनम् अस्ति किन्तु तत् स्थायी परिवर्तनम् अस्ति, समानरूपेणैव चलति। अद्य सोमवासरः अस्ति, निश्चयेन वक्तुं शक्यते श्वः मङ्गलवासरः भविष्यति। अत्र परिवर्तनम् अस्ति किन्तु स्थायी परिवर्तनम् अस्ति। श्रावणमासः चलति, तदनन्तरं भाद्रपदमासः आगमिष्यति। अपरिवर्तनशीलं परिवर्तनम् अर्थात् ज्ञातुं न शक्यते, अहं न अवगच्छामि यद् इदानीं श्रावणमासः अस्ति किन्तु श्रावणमासस्य परिसमाप्तौ अन्यः भाद्रपद एव भविष्यति वा आश्विनमासः भविष्यति वा कार्तिकमासः भविष्यति वा चैत्रमासः भविष्यति, न ज्ञायते। तर्हि तत् परिवर्तनम् अपरिवर्तनशीलं परिवर्तनं भविष्यति, किन्तु एतत् तु स्थायी वर्तते, वयं जानीमः। तर्हि स्थायी परिवर्तनविषये अस्थायी परिवर्तनविषये पुनः किमपि किञ्चित् विभागं कृत्वा किञ्चित् लिखित्वा विषयः अयं स्पष्टः कर्तव्यः। भवद्भिः अत्र अहं किं कथयामि तत् प्रायः भवन्तः अवगच्छन्ति एव, किन्तु तथापि अहं बहु जागृतावस्थायां निष्ठया च एतत् कथयितुं प्रतिपादयितुम् इच्छामि। यत् सत्यं भवति तत् त्रिकालाबाधितं सत्यं भवति, एवं च तत् स्थायी भवति। एवं च स्थूलसूक्ष्मशरीराभ्यां ये केचन अनुभवाः भवन्ति ते असत्याः भवन्ति, मिथ्याः भवन्ति, असत्याः भवन्ति। एवं च तथापि एतेषां सर्वेषाम् उपरि किमपि तत्त्वं विराजते, तत् तत्त्वमस्ति अहं तत्त्वं। सः पदार्थः अस्ति अहं पदार्थः, एतदेव वक्तव्यमस्ति। अतः अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति। भवद्भिः अद्यापि अयं जनः शान्त्या श्रुतः, तदर्थं भवन्तः धन्यवादार्हाः। द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। ओम।